पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम् अस्तु प्रणामः महोदय। नमस्कारः प्रसाद महोदय। इदानीं नमस्कारः महोदय। नमस्कारः, स्वागतं। पुटसङ्ख्या 100। तत्र अष्टमपाठस्य 11 अभ्यासः अस्ति। एते सुभाषिते उच्चैः पठता तत्र क्तप्रत्ययान्तरूपाणि चित्वा अधः लिखता। प्रथमं सुभाषितमस्ति भोगान् भुक्ता वयमेव भुक्ताः तपो न तप्तं वयमेव तप्ताः कालो न यातो वयमेव याताः तृष्णा न जीर्णा वयमेव जीर्णाः। अतः क्तप्रत्ययान्तरूपाणि कानि सन्ति? भुक्ता भुक्ताः, अनन्तरं तप्ताः तप्तं तप्ताः, द्वयमपि। याताः याताः, तृष्णा प्रत्ययान्तं नासिक् जीर्णा जीर्णाः इति द्वयम्। पुनः प्रथमवाक्ये पदद्वयमस्ति भुक्ताः भोगाः न भुक्ताः वयमेव भुक्ताः इति पदद्वयमपि क्तान्तमेव अस्ति। तपो न तप्तम् एकं तप्ताः इत्यपि क्तान्तं। कालः न यातः या प्रापणे इति धातुः याति यातः यान्ति गच्छन्ति इत्यर्थः। तत्र क्तप्रत्यये यातः यातवान् इति रूपाणि। अत्र एकवचनं यातः इति एकवचनम् अनन्तरं याताः इति बहुवचनं। जीर्णा इति स्त्रीलिङ्ग एकवचनं जीर्णाः इति पुंलिङ्ग बहुवचनम् इति एतानि 8 पदानि सन्ति। तत्र प्रथमवाक्येदस्य भुक्ताः भुक्ताः बहुवचनमस्ति, अतः समानं दृश्यते। अन्यत्र सर्वत्रापि द्वयं द्वयमस्ति। अस्य श्लोकस्य भावमपि एकवारं पश्यामः। अस्माभिः अत्र भोगाः न भुक्ताः कर्तृपदं नास्ति, अतः भुक्ताः इति कर्मणि प्रयोगः। भुक्तवान् इति वयं पठितवन्तः। भुजधातुः क्तप्रत्ययः कर्मणि भवति न तु कर्तरि, अतः कर्तृपदम् अस्माभिः स्वीक्रियते। प्रातः उत्तिष्ठामि इति वाक्ये क्रिया कर्तृपदं नास्ति, तर्हि किं स्वीकुर्मः? अहमिति पदम् योजयामः। यतः उत्तिष्ठामि इति उत्तमपुरुषे एकवचनम्, अतः अहमिति पदं योजनं कर्तृपदं स्वीक्रियते। एवमेव तर्हि अहमित्येव किमर्थम् इति प्रश्नः भवति। अग्रे कर्तृपदमस्ति वयम् इति पदम्, अतः अत्रापि कर्तृपदं वयमित्येव स्वीकरणीयम् इति नियमः। नाम यस्मिन् सन्दर्भे वाक्यमस्ति तदनुसारम् अत्र पदं योजनीयं। वयमेव भुक्ताः इति पदमागतं, कर्तृपदं नास्ति, अतः वयमित्येव अत्रापि स्वीकुर्मः। किन्तु कर्मणि इति कृत्वा तृतीयाविभक्तौ पदं स्वीक्रियते। अस्माभिः भोगाः सुखानि न भुक्तानि न आस्वादितानि इत्यर्थः। भोगाः ऐश्वर्यं सम्पत् धनं एतादृशभोगाः ये सन्ति ते अस्माभिः न भुक्ताः, అంటే భోగాలు మా చేత అనుభవింపబడలేదు ఇత్యర్థः। किन्तु किमभवत्? भोगैः वयमेव भुक्ताः। ते भोगाः किं कृतवन्तः? अस्मानेव भुक्तवन्तः इति कर्तरि। कर्मणि भोगैः वयं भुक्ताः। वयं लोके चिन्तयामः अहं सुखम् अनुभवामि, कष्टम् अनुभवामि,
धनं सम्पादयामि धनस्य आस्वादनं करोमि इति न लालच् इति हिन्दी भाषायां भवति नाम కోరికలు మనల్ని వాటి వశపరుచుకుంటాయి इत्युक्ते वयं भोगान् भुञ्जामहे इति अस्माकं चिन्तनं किन्तु भोगाः अस्मान् भुञ्जते इति भावः अग्रे अस्माभिः तपः न तप्तं अस्माभिः तपः न तप्तं तप्तम् इत्युक्ते न आचरितं तपस्सु चेयबडलेदु इत्यर्थः तपः इति कर्मपदं किन्तु तपः इति कीदृशं पदं कोऽपि वक्तुं शक्नोति नपुंसकलिङ्गं नपुंसकलिङ्गपदं समीचीनं मनः मनसि मनांसि तपः तपसि तपांसि इति समीचीनम् उत्तमम् उत्तरं तपः अस्माभिः न आचरितं किन्तु तपसा वयमेव परितप्ताः अत्र पूर्वतनवाक्ये अनुभवः इत्यर्थः किन्तु अत्र पदद्वयस्यापि अनुभविंचडम् इत्येव किन्तु अत्र तपश्शब्दस्य कः अर्थः अस्ति प्रथमतपश्शब्दस्य अर्थः तपस्या द्वितीयतप्तधातोः परितप्ताः तपसा वयमेव किं वदामः मार्चिवेयबडनं तादृशः अर्थः वयं तपस्यां न कृतवन्तः यदि कृतं तर्हि अस्माभिः सुखं प्राप्यते किन्तु तपः न कृतम् अतः तपसा एव वयं परितप्ताः दुःखिनः अथवा मार्चिवेयबडनम् इत्यर्थः तपधातोः सोऽपि अर्थः अस्ति अग्रे कालः न गतः कुत्रापि कालः अत्रैव अस्ति किन्तु वयमेव बाल्यकालावस्थतः वृद्धावस्थां प्राप्य मरणमपि प्राप्तवन्तः वयमेव गताः कालः अत्रैव अस्ति कालः कुत्रापि न गच्छति कालः शाश्वतः एकत्रैव तिष्ठति किन्तु वयमेव आगच्छामः गच्छामः यदा सैकल् भवति आङ्ग्लभाषायां सैकल् शब्दः अस्ति चक्रम् इव गच्छति आगच्छति उपरि अधः जीवनं चलति तथा वयमेव गताः तृष्णा तृष्णा इत्युक्ते कोरिकलु तृष्णा कदापि जीर्णा न अभवत् किन्तु तृष्णा कारणेन वयमेव जीर्णाः स्मः వాటి వెనకాల పడుతూ మనమే నశించిపోయాము ఇత్యర్థः భోగాన భుక్తా వయమేవ భుక్తాః తపో న తప్తం వయమేవ తప్తాః కాలో న యాతో వయమేవ యాతాః తృష్ణా న జీర్ణా వయమేవ జీర్ణాః इति सुभाषितम् अत्र कोऽपि प्रश्नः अस्ति कस्यापि तप्तम् एकवारं विवरणकं महोदय तप्तम् इति न तप्तं तप्ताः इति तपः न तप्तं तपस्सु చేయబడలేదు न आचरितं तपति इत्युक्ते तपस्यां करोति इत्यर्थे तप्तम् इत्यर्थः तपस्या कृता न तप्तम् इत्युक्ते तपस्या न कृता तपस्सु చేయలేదు इत्यर्थे तपधातोः अर्थः द्वितीयतपधातोः अर्थः तपस्या इति न మాడివేయబడడం అలా లేదు జీర్ణింపచేయడం లేదు కష్టముల పాలు చేయడం తపస్సు చేయని కారణము ద్వారా కష్టములను అనుభవించాలి తపస్సా శబ్దस्य अर्थः వనం గత్వా సన్యాసం స్వీకృత్య తపస్సా इति न ध्यानं भवितुमर्हति आचारः भवितुमर्हति उपासना भवितुमर्हति एकस्मिन् विषये एव अत्यन्तं श्रद्धया कार्याचरणं भवति यथा सत्यव्रताचरणं सा तपस्या अस्ति हरिश्चन्द्रस्य तपस्या अस्ति सत्यकथनं कर्णस्य तपस्या अस्ति दानं तादृशम् उत्तमकार्यं यः करोति सा तपस्यां करोति इति भावः यदि तादृशं कार्यं यः न करोति भिन्नभिन्नकारणैः दुःखम् अनुभवति చెడు అలవాట్లు రావడం చెడు పనులు చేయడం వీటి ద్వారా అతను దుఃఖముల పాలవుతాడు ఇది భావः అవగతవతి వా సూర్యుడు తపింపజేస్తున్నాడు అంటారు ఆ తపధాతువు ఇక్కడ ఇదాनीं सर्वे वयं सूर्येण तप्ताः स्मः उष्णकारणेन सः अत्र तपधातुः अस्ति सर्वे अवगतवन्तः खलु पूर्वं तपधातोः तपति तपतः तपन्ति इत्युक्ते तपस्यां करोति इत्यर्थः अत्र तप्ताः इत्युक्ते सूर्येण वयं सर्वेपि परितप्ताः
इदानीं ग्रीष्मकालः खलु सः अर्थः। अन्यः कोऽपि प्रश्नः अस्ति कस्यापि? अस्तु अग्रे। अद्यैव हसितं गीतं पठितं यैः शरीरिभिः अद्यैव ते न दृश्यन्ते कष्टं कालस्य चेष्टितम् इति श्लोकः। अस्मिन् श्लोके तप्रत्ययान्तपदानि कानि सन्ति? हसितं पठितं हसितं गीतं पठितं कष्टं चेष्टितम् उत्तमम्। अस्य श्लोकस्य अर्थः कोऽपि वक्तुं शक्यते वा? अर्थं कोऽपि वक्तुं शक्नोति? ఏవ ఈ రోజే నవినట్టు అద్యైవ అద్య ప్లస్ ఏవ అద్యేవ హసితం ఈ రోజు నవినట్లయితే గీతం పఠితం గీతను చదవడానికి యైహి శరీరభిహి అంటే యైహి ఎవరి చేతనైతో శరీరముతో తృతీయలో ఉన్నది శరీరిభిహి శరీరముతో అద్యైవతేనే దృశ్యంతే ఈ రోజే వాళ్ళు చూడకపోయినట్లయితే కష్టం కాలస్య కష్టానికి ద్వితీయ కాలస్య కాలం యొక్క చేష్టితం కష్టానికి గురవుతారు అన్నది. తప్పైతే మన్నించండి. प्रयत्नं कृतवती समीचीनम्। अत्र जीवनसत्यं वदति अत्र श्लोके सुभाषितकारः यः सुभाषितं लिखितवान् सः वदति शरीरिभिः शरीरम् अस्य अस्ति इति शरीरी। गुणी इति शब्दस्य अर्थः कः? गुणम् अस्य अस्ति। रोगी रोगम् अस्य अस्ति इति शरीरी शरीरम् अस्य शरीरिणः के सन्ति? वयं सर्वेपि मानवाः पशवः। शरीरिभिः यैः शरीरिभिः ఎవరి చేతనైతే మానవుల చేత ఏ మానవుల చేతనైతే ఇత్యర్థం స్వీకరించండి. ఎవరి చేతనైతే మానవుల చేత అని తృతీయలో చెప్పాలి సంస్కృతంలో. ఇక్కడ ఏ మానవుల చేతనైతే ఇత్యర్థ. అద్య ఏవ అద్య ఇత్యుక్తే అస్మిన్ సమయే హసితం గీతం పఠితం తదేవ హసితం తదేవ గీతం తదేవ పఠితం न इदानीं मम समयः नास्ति श्वः अहं हसामि श्वः अहं गीतं गायामि श्वः अहं भागवतं पठिष्यामि रामायणं पठिष्यामि इति केचन चिन्तयन्ति किन्तु यः शरीरी अस्ति जनः अद्य यत् पठितवान् तदेव पठितम् अद्य यद् गीतवान् आनन्देन तदेव गीतम् अद्य यद् हसितं तदेव हसितं न अहं श्वः करिष्यामि समयः नास्ति अग्रिमवर्षे अग्रिमसंवत्सरे अग्रिमकाले अहं करिष्यामि इति पोस्ट्पोन् करोति तत् न भवति इति वदति। यतः अद्यैव अधुनैव ते न दृश्यन्ते के शरीरिणः। वयं जानीमः कदा कस्य मृत्युः भवति कदा कस्य किं भवति इति वक्तुं न शक्नुमः। तत् कष्टं कालस्य चेष्टितं कालः इत्युक्ते अत्र समयः इति वक्तुं शक्नुमः। यमः इत्यपि अर्थः अस्ति कालशब्दस्य समयः इत्यपि अर्थः अस्ति यमः यमस्य व्यवहारः अथवा कालस्य व्यवहारः। कालः कदापि अस्मान् शाश्वतरूपेण न पश्यति। अद्य हसामः तदेव हसितं जीवने श्वः हसामि श्वः पठामि श्वः गायामि इति या चिन्तयति तत् न भवति। कारणम् अद्यैव ते न दृश्यन्ते अद्यैव तेषां मरणं सम्भवति अद्यैव तेषां दुःखं भवितुम् अर्हति अद्यैव ते न दृश्यन्ते मृताः भविष्यन्ति। कारणं किं कष्टं मानवस्य कष्टम् इति कालस्य चेष्टितं कालस्य व्यवहारः इत्यर्थः। अतः अद्यैव कार्यं साधनीयं। संस्कृते अपरमेकं वाक्यमस्ति गृहीत एव केशेषु मृत्युना धर्ममाचरेत्। क्षणशः कणशश्च विद्यामर्दनं अच्छा तद्भिन्नं
గృహీత ఇవ కేశేషు మృత్యునా ధర్మమాచరేత్. అస్మాకం ధర్మ ఆచరణం కథం కరణీయం ఇత్యుక్తే సः వదति మృత్యుः ఆగత్య భవతः కేశాన్ గృహీతవాన్, केशेषु अस्मान् गृहीतवान् अस्ति, तर्हि किं करिष्यति? मृत्युः यदा अस्मान् गृह्णाति अस्मान् परलोकं नयत्येव, यमलोकं नयत्येव, तर्हि अस्माकं जीवनम् अत्र समाप्तमिति ज्ञातम् इति मत्वा अला अनुकुनि धर्मम् आचरेत्. गृहीत इव केशेषु मृत्युना केशेषु गृहीतः इव धर्ममाचरतु. नाम समयः समाप्तः मम, अस्तु एतदेकं कार्यं कृत्वा आगच्छामि, एतद् इदानीं करणीयमेव, यतः नो ఛాన్స్, अग्रे अवसरः एव नास्ति इति प्रतिक्षणं चिन्तनीयं. यदा मृत्युः गृह्णाति तदा अहं धर्माचरणं करोमि इति न, गृहीत इव అలాగా ఇప్పుడు వచ్చి యముడిని తల మీద చేయబెట్టి పట్టుకున్నాడు, తీసుకెళ్ళడానికి రెడీగా ఉన్నాడు అనుకొని ప్రతిక్షణము ధర్మాచరణం చేయాలి. ధర్మాచరణం కథం? గృహీత ఇవ కేశేషు మృత్యునా ధర్మం ఆచరేత్. తథైవ జీవనే సుఖం దుఃఖం కష్టం హాసః ఆనందः సంతోషः इति सर्वदा आगच्छन्ति गच्छन्ति. तस्मिन् क्षणे अस्माभिः किं करणीयं? तस्य आस्वादनं करणीयं. हासः भवेत्, गीतगायनं, पठनम्, अध्ययनं, स्वाध्यायः इत्यादिकं सर्वं करणीयमस्ति. न अद्य अहं श्रान्तः अस्मि, श्वः करिष्यामि इति यदि कोऽपि चिन्तयति, श्वः इति अस्माकं जीवने नास्ति इत्येव तदपि वाक्यमस्ति. गृहीत इव केशेषु मृत्युना धर्ममाचरेत्. सैव अर्थः अस्ति. అదేవ హసితం, ఈరోజు నవ్విందే నవ్వింది, ఈరోజు పాడిందే పాడింది, ఈరోజు చదివిందే చదివింది. అదేవ తే న దృశ్యంతే, ఈరోజు సాయంత్రమే వాళ్ళు కనపడరు. కష్టం కాలస్య చేష్టితం, తత్ర కాలః యమః వా సమయः అస్మాన్ నయతి ఇది శ్లోకస్య భావः. అస్తు, అత్ర కోऽपि प्रश्नः अस्ति कस्यापि? महोदय, आम् वदतु महोदय. प्रश्नं तस्य लट्लकार किं भवति महोदय? लट्लकारम् एकवारं पश्यामि, एकवारं. तावत् अन्यः कोऽपि प्रश्नः स्यात् पृच्छन्तु, तावत् अहं वदामि एकवारं. कषतः कषन्ति इत्येव धातुः अस्ति महोदय. हिंसा इत्यर्थः. कषति कषतः कषन्ति इति रूपम्. धन्यवादः महोदय. उभयपदी, आत्मनेपदी अपि अस्ति, परस्मैपदी अपि अस्ति. మహోదయ वदतु भगिनि. మహోదయ ఇక్కడ కష్టం తాప్రత్యం కాదు కదా మహోదయ? तप्रत्ययः अस्ति, भावार्थे अस्ति. కష్టం కాలస్య చేష్టితం. కష్టము అనేటువంటిది మనకి, కష్టము అనేటువంటి కలిగేటువంటి భావం ఉంది కదా, భావవాచక శబ్దం, క్రియావాచకం కాదు, భావవాచకం. అటువంటి కష్టం అనేది కాలస్య చేష్టితం, కాలము యొక్క వ్యవహారం, కాలము ద్వారా చేయబడినది ఇత్యర్థ. అత్ర చేష్టితం ఇత్యత్ర తప్రత్యయసి స క్రియాం బోధయతి, కష్టమితి భావం బోధయతి, మనకు కలిగేటువంటి కష్టములు అనేటువంటివి ఇత్యర్థ. మహోదయ, ఇక్కడ కాలస్య చేష్టితం కష్టం అంటే అనూహ్యం అని కూడా అనుకోవచ్చునా? కష్టము అనేటువంటిది అంటే మనకి కలిగేటువంటి బాధలు సుఖ దుఃఖాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా మనం స్వీకరిస్తాం కదా. కష్టాలు దుఃఖాలు మరణం అనేటువంటివి ఏవైతే ఉన్నాయో అవన్నీ కూడా కాలము ద్వారా నిరంతరం జరుగుతూనే ఉంటుంది. ఇవాళ ఉన్నాము, ఇక్కడ శాశ్వతంగా ఉన్నాము అనుకుంటాం, కానీ సాయంత్రానికి మనకి మారిపోతుంది. అలా అది మరణం అని తీసుకోవచ్చు, కష్టం కూడా కావచ్చు. ఇప్పుడు రామాయణం చదవాలి, భగవద్గీత చదవాలని అనుకున్నాం, రేపు చదువుతానని వాయిదా వేసాం. పాఠం చెప్పే అధ్యాపకులు దొరక్కపోవచ్చు, మనకే సమయం దొరక్కపోవచ్చు, మనకే ఏదైనా దుఃఖం కలగచ్చు, మనకే రుచిపోవచ్చు. ఇవన్నీ కష్టముల యొక్క భావాలు, భావవాచక శబ్దం అన్నమాట. ఇబ్బందులు అని తెలుగులో చెప్పుకోవచ్చు సరళంగా. కష్టం అంటే ఇబ్బందులు, ఇబ్బంది తెలుగులో ఏకవచనంలో తీసుకుంటే ఇబ్బంది.
ఇబ్బందులు అనేటువంటిది ప్రతి క్షణము, లేదు విఘ్నం అని తీసుకోవచ్చు. అక్కడ ప్రతి క్షణము మనకు కనబడుతూ ఉంటుంది. నేను ఒక గంట తర్వాత సాయంత్రం ఇది చేస్తాను అని అనుకుంటాం, కానీ ఆ లోపల మనకి కలగాల్సిన కష్టాలు ఇబ్బందులు కలిగిపోతాయి. అదనమాట. స్పష్టమండి? మా అర్థమైందా మీరు అడిగిన ప్రశ్న రమణమ్మ గారు? అర్థమైంది మహోదయ. థ్యాంక్ యూ. భవతు తర్हि इदानीं नूतनं पाठं पठामः. पाठस्य नाम अस्ति ब्रह्मार्पणम्. अत्र पाठ्यविषयः अस्ति सति सप्तमी इति बिन्दुः विषयः. यदा गतकक्षायां वयं गतपाठे क्तप्रत्ययविषये पठितवन्तः, इदानीं सति सप्तमी प्रयोगं पठामः. यदा कर्तरि कर्मणि भावे इति प्रयोगाः सन्ति, विशेषणविशेषभावः इति कश्चन प्रयोगविशेषः अस्ति, तथैव वाक्ये सति सप्तमी प्रयोगः भवति. तस्य विषये अध्ययनं कुर्मः. किञ्चित् आदौ पाठं पठामः. एतेषु गीतावाक्येषु स्थूलाक्षरैः मुद्रितानि पदानि सावधानं परिशीलयेत. प्रथमाध्यायस्य 20 श्लोकः अस्ति. 20 श्लोकः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदम् आह महीपते. एतद् संजयः धृतराष्ट्रं वदति, हे महीपते, हे राजा, हृषीकेशं कृष्णं पाण्डवः अर्जुनः तदा तस्मिन् समये इदं वाक्यम् आह, एतद् वाक्यम् उक्तवान्. कीदृशः, किं कृत्वा? धनुः उद्यम्य, धनुस्सुनु एक्कुपेट्टि, धनुः धृत्वा कृष्णम् उद्दिश्य वदति, हे कृष्ण इति अग्रे वदति. एतद् वाक्यं कः उक्तवान्? सञ्जयः धृतराष्ट्रम् उक्तवान्. हे धृतराष्ट्र, महीपते राजा, पाण्डवः धनुः उद्यम्य हृषीकेशं तदा तस्मिन् समये इदं वाक्यम् आह. कस्मिन् समये इति प्रश्नस्य प्रवृत्ते शस्त्रसम्पाते, यदा शस्त्राणां प्रयोगः आरब्धः अस्ति, प्रवृत्तः अस्ति, तस्मिन् समये, नाम सर्वेपि शस्त्राणि धृत्वा शस्त्रविमोचनार्थं सिद्धाः सन्ति. तत्समयं दृष्ट्वा अर्जुनः कृष्णं प्रति वाक्यम् उक्तवान्. किं वाक्यम् उक्तवान् इति वयं तस्मिन् भगवद्गीतायां पठामः. किन्तु अत्र यदा यस्मिन् समये शस्त्रसम्पातः प्रवृत्तः तदा अर्जुनः कृष्णम् उक्तवान् इति वाक्यं पश्यतु. किन्तु अत्र यदा तदा इति वाक्यं नास्ति. प्रवृत्ते इति सप्तमी विभक्तिः अस्ति. क्रियां बोधयति, जरिगिनपुडु. किं? शस्त्रसम्पातः, किन्तु सप्तम्यां प्रयोगः अस्ति. पश्यतु, शस्त्रसम्पातము జరిగినటువంటి సందర్భములో ఇది కాలం బోధయితుం, యదా తదా ఇది వాక్యం బోధయితుం, किन्तु यदा तदा इति प्रयोगः नास्ति. तत्र का विभक्तिः अस्ति पदद्वये? सप्तमी द्वारा एव समीचीनं तम् अर्थं बोधयितुं प्रयत्नं करोति कविः. यस्मिन् समये शस्त्रसम्पातः जातः तस्मिन् समये पाण्डवः एतत् कृतवान् इति वाक्यम्. अग्रे अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे. अजः, अजः इत्युक्ते न जातः. आत्मा न जन्म प्राप्नोति न मरणं प्राप्नोति. कस्य जन्म भवति? शरीरस्य आरम्भः भवति, शरीरस्य मरणं भवति. अजः, सः आत्मा अजः, न जायते इति अजः. नित्यः, सर्वदा भवति. शरीरं
10 वर्षाणि 40 वर्षाणि 80 वर्षाणि 100 वर्षाणि तिष्ठति, अनन्तरं जीर्णं भविष्यति। किन्तु आत्मा शाश्वतः। अयम् आत्मा अजः नित्यः शाश्वतः पुराणः। पुराणः इत्युक्ते बहुकालतः अस्ति। सः कीदृशः अस्ति? सः किं क्रियते इत्युक्ते न हन्यते। सः आत्मा न हन्यते। कस्मिन् सन्दर्भे कीदृशे इत्युक्ते यत् शरीरमस्ति तद् हन्यमानमस्ति। శరీరానికి చావు పుట్టగలు ఉంటాయి, ఆత్మకు చావు పుట్టగలు ఉండవు. చంపబడేటువంటి గుణము కలిగినటువంటి ఈ శరీరములో ఆత్మ నహన్యతే. హన్యమానే శరీరే పురాణः శాశ్వతः అజः నిత్యः అయం ఆత్మా न हन्यते. अत्र पश्यन्तु, हन्यमाने शरीरेति सति सप्तमी प्रयोगः अस्ति. अग्रे रजस्येतानि जायन्ते विवृद्धे भरतर्षभा. अत्र सप्तमी विभक्ति पदानि कानि सन्ति वदन्तु? जायन्ते विवृद्धे. जायन्ते सप्तमी वा? रजसी रजसी विवृद्धे. रजसी विवृद्धे यदा रजोगुणः विवृद्धः वर्धितः भवति तदा एते दुर्गुणाः इति अग्रे अस्ति, श्लोके पठितुं शक्नुमः. ते वर्धन्ते अथवा ते जायन्ते. ते दुर्गुणाः जायन्ते, एतानि भवन्ति. कानि इति वयं श्लोकान्तरं पश्यामः. किन्तु कदा इति प्रश्नस्य उत्तरं किम्? यदा रजोगुणः वर्धते तदा विवृद्धे रजसि एते गुणाः भवन्ति, एते दुर्गुणाः भवन्ति इति वाक्यं. तर्हि रजोगुणः यदा वर्धते तदा एते गुणाः जायन्ते इति यदा तदा इति वाक्यं वक्तुं कः प्रयोगः कृतः अस्ति? सप्तमी प्रयोगः कृतः. सति सप्तमी. समीचीनं. द्वितीयम् अग्रिमं वाक्यमपि समानमस्ति. तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन. हे अर्जुन, तमोगुणः यदा वर्धते तदा एते गुणाः, एतानि कार्याणि भवन्ति शरीरे इति वदति. अत्रापि यदा तमोगुणः वर्धते तदा इत्यर्थं बोधयितुं सप्तमी प्रयोगः कृतः. अग्रिमम् अन्तिमं वाक्यमपि अस्ति, समानं वाक्यं. यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत्. सत्त्वगुणः यदा प्रवृद्धः भवति तदा प्रलयं याति देहभृत्, मरणं प्राप्नोति. सत्त्वगुणस्य सम्यक् विकासः यदा भवति तदा सः मृत्युम् अथवा शाश्वतं लोकं प्राप्तुं शक्नोति. देहभृत्, देहं भरति इति देहभृत्, देहाన్ని ధరించిన వ్యక్తి. यदा शरीरी तदा देहभृत् अपि मानवम् अर्थं बोधयति. अस्तु, एतेषु वाक्येषु सन्देहः अस्ति कस्यापि? देहं भगति इति देहभृत् वा महोदय? देहं भरति. भरति. अग्रे स्थूलाक्षरैः लिखितानि एतानि पदानि सावधानं परिशीलयत. प्रवृत्ते शस्त्रसम्पाते पाण्डवः अर्जुनः आह. रजसि विवृद्धे एतानि जायन्ते, हन्यमाने शरीरे आत्मा न हन्यते. तमसि विवृद्धे एतानि जायन्ते, सत्त्वे प्रवृद्धे देहभृत् प्रलयं याति. अत्र सति सप्तम्याम् अस्मिन् सन्दर्भे इदं जायते इत्यर्थे सप्तमी विभक्ति द्वयं भवति. अतः एव सति, एतत् सति एवं भवति इत्यर्थे सप्तमी विभक्ति पदद्वयं भवति. अतः एव सति
क्रियां बोधयति, द्वितीयं यद् जातमस्ति तत् बोधयति सप्तमी, पदद्वयं भवति। यथा पश्यन्तु, प्रवृत्तः क्रियां, विवृद्धः क्रिया, हन्यमानः क्रिया, पुनः विवृद्धः क्रिया, प्रवृद्धेति क्रिया। एतद् कार्यं यदा भवति तदिदं भवति इति पदतया भवति। पदद्वयं सप्तम्यां भवति, एकं क्रियां बोधयति। अस्तु, एतेषु उदाहरणेषु शस्त्रसम्पातेः प्रवृत्तिः, पाण्डवे वचनम् इत्यादिना प्रतिवाक्ये द्वे क्रिये भवतः। आहा उक्तवान् इति एकं मुख्यं क्रियापदं, तत्सन्दर्भं बोधयति शस्त्रसम्पातप्रवृत्तिः इत्यपि क्रिया, द्वे क्रिये भवतः। तत्र एका क्रिया ज्ञापिका, अन्या तु ज्ञाप्या। ज्ञापिका इत्युक्ते बोधिका, बोधयति, आहा इति बोधयति। ज्ञाप्या इत्युक्ते या बोध्यते इति। ज्ञापिका क्रिया यत्र भवति ततः सप्तमी। इयं सति सप्तमी इत्युच्यते। वयम् अधुना इमं विषयं जानीमः। पुनः पश्यन्तु, क्रियाद्वयमस्ति। एका क्रिया ज्ञापिका, किं प्रवृत्ते शस्त्रसम्पाते पाण्डवः उक्तवान्। पाण्डवः कदा उक्तवान् भोः इत्युक्ते यदा शास्त्रसम्पातः जातः। एते गुणाः कदा जायन्ते भोः इत्युक्ते रजसि विवृद्धे। एतत् ज्ञापयति ज्ञापिका। रजसि विवृद्धे, प्रवृत्ते शस्त्रसम्पाते, हन्यमाने शरीरे। एतानि पदानि ज्ञापकक्रियापदानि अथवा ज्ञापिका क्रिया इति वदामः। ज्ञापिका क्रिया, ज्ञापकक्रियापदानि इति वदामः। तर्हि ज्ञाप्या क्रिया का अस्ति इत्युक्ते आहा, जायन्ते, हन्यते, याति। एतानि पदानि జ్ఞాప్యక్రియాపదాని. తెలియచేసేటువంటివి ముందరవి, తెలియబడేటువంటిది రెండవ క్రియాపదము ఇది భావ. एतावत्पर्यन्तं पठितवन्तः, अवगतवन्तः. अग्रे कथं पठामः, कथागमनात् पूर्वम् एषः विषयः स्पष्टः भवेत्. अग्रवाक्यम् ఒకసారి చెప్తా. సత్వే ప్రవృద్ధే దేహభృత్ ప్రళయం యాతి అని అన్నారు కదా, ఒకసారి. సంధ్యా మहोदय उच्चैः वदतु, भवत्याः ध्वनिः बहु न्यूनतया श्रूयते. సత్వే ప్రవృద్ధే దేహభృత్ ప్రళయం యాతి, ఇది నాకు ఒకసారి చెప్తారా? तदत्र नास्ति इति वा? అది నాకు కొంచెం అర్థం అవ్వలేదు, ఒకసారి చెప్తారా? ఏదమ్మా? సత్వే ప్రవృద్ధే దేహభృత్ ప్రళయం యాతి. సత్వగుణం యదా ప్రవృద్ధం భవతి, సత్వగుణం పెరిగినప్పుడు దేహభృతి, శరీరం కలిగిన మానవుడు ప్రళయం, మోక్షాన్ని పొందుతాడు. అంటే శరీరాన్ని వదిలిపెట్టేటువంటి పరిస్థితికి వెళ్తాడు. సత్వగుణం పెరిగే కొద్దీ రజోతమో గుణాలు రెండు తగ్గిపోతాయి కాబట్టి ముని మహర్షుల యొక్క స్థితికి వెళ్తూ ఉంటాడు. కాబట్టి ఆ పూర్తిగా పెరగగానే అతను మోక్షాన్ని పొందేటువంటి స్థితికి వెళ్తాడు ఇత్యర్థ. ధన్యవాదం మహోదయం. నాకు మృత్యు అన్నట్టు అర్థమైంది. మోక్షం అంటే మోక్షం ఇది స్వీకరోతు. మృత్యు ఇత్యుక్తే శరీరస్య త్యాగः. శరీరత్యాగానంతరం उत्तमकार्याणि यः करोति सः मोक्षं प्राप्नोति, अधमकार्याणि यः करोति सः पुनः जन्म प्राप्नोति. तद् अस्माकं कर्मानुसारं भवति. अतः प्रलयशब्दस्य मृत्युः वा मरणं वा मोक्षं वा कमपि अर्थं स्वीकरोति. मोक्षमिति शुद्धं महोदय. अत्र सत्त्वगुणकारणेन मरणसूचकमस्ति, नाम जीवनस्य समाप्तिं बोधयति. किन्तु कर्मसिद्धान्तानुसारं सः मोक्षं प्राप्य शाश्वतलोकं प्राप्नोति वा अथवा नरकलोकं प्राप्नोति वा इत्युक्ते सत्त्वगुणकारणेन मोक्षप्राप्तिः न भवति. तेन कृतस्य कार्यस्य कारणेन भवति सः. यदि पुण्यकार्याणि कृतवान् आजीवनं तर्हि तस्य मोक्षप्राप्तिः भवति. एवं कर्मसिद्धान्तः अपि अस्ति खलु. तत्र सत्त्वं इदानीं तात्कालिकसत्त्वगुणः, सर्वत्र जीवेषु समभावदर्शनम् इति. अवगतं महोदय, धन्यवादः. एवम्. एकां कथां पठामः एकवारं. कदाचित् महामुनिः व्यासः
यमुनानद्याः अन्यत् तीरं गन्तुम् इष्टवान्। अन्यत् इत्युक्ते अपरम्, अस्मिन् तीरे अस्ति एतत् तीरम्, अन्यत् तीरम् इत्युक्ते द्वितीयं రెండవ వైపు తీరం गन्तुम् इष्टवान्। सः नौकायाः प्रतीक्षां कुर्वन् नदीतीरे स्थितवान्। एवं तस्मिन् स्थिते, तस्मिन् వ్యాసే స్థితే ఇత్యర్థः। అక్కడ ఉన్నప్పుడు, వ్యాసుడు అలా వెదురు చూస్తూ ఉన్న సందర్భంలో కాశ్చన గోప్యः దుగ్ధం నవనీతం చ గృహీత్వా తత్ర ఆగతాः। ताः अपि नौकां प्रतीक्षमाणाः तत्र स्थिताः। किन्तु सूर्ये अस्तं गते अपि नौका नागता। एतस्य वाक्यस्य अर्थं कोऽपि वक्तुं शक्नोति? అస్తమయం అయినా కానీ నౌక రాలేదు. సూర్యः అస్తం గతः తదాపి నౌకా నాగత, అప్పటికి కూడా సమీచీనం। సూర్యే అస్తం గతే, సూర్యः అస్తం గతः తదా अपि नौका नागता। अत्र सूर्यः अस्तं गतः इति प्रथमायामपि प्रयोक्तुं शक्नुमः, किन्तु तस्मिन् समये तत्काले इति कालवाचकं बोधयितुम् अत्र क्रियायाः गता इत्यस्य कर्तृपदस्य सूर्यस्यापि सप्तमी प्रयोगः भवति। तस्मिन् व्यासे स्थिते, पूर्वतनवाक्ये पश्यन्तु, यदा व्यासः तत्र स्थितः तस्मिन् समये इति बोधयितुं व्यासवाचक వ్యాసుని తెలిపేటువంటి సర్వనామ శబ్దం సహ వ్యాసః ఇత్యర్థే। సహ అనేటువంటి దానికి సప్తమి, స్థితి అనేటువంటి కూడా సప్తమి। సహ వ్యాసः యదా స్థితः తదా ఇది సామాన్యవాక్యం, కింద సప్తమి తస్మిన్ వ్యాసే స్థితే ఇది సప్తమి విభక్తి। ఇక్కడ వ్యాస శబ్దానికి బదులుగా సర్వనామవాచకం వాడబడింది కాబట్టి అక్కడ వ్యాస శబ్దం అవసరం లేదు। అగ్రే మహామునే కాపి నౌకా నాగతా ఏవ ఇదానీం కిం కరవామా इति ताभिः पृष्टं। व्यासः उक्तवान् चिन्ता मास्तु, अहं भवतीः नदीं तारयामि, परन्तु नौकायाः प्रतीक्षां कुर्वन् अहं श्रान्तः अस्मि। महत्यां बुभुक्षायां सत्याम् अहं किमपि कर्तुम् अशक्तः। यदा महती बुभुक्षा भवति, सति इत्युक्ते भवति इत्यर्थः। अस् इति धातुः अस्ति खलु, अस्ति स्तः सन्ति, तस्य शत्रन्तं रूपं सन् सन्तौ सन्तः। भवन् गच्छन् पठन् लिखन् అని ఉన్న చోట శత్రు ప్రత్యయం ఉంది తెలుసు కదా। సతి అన్నదానికి అస్తి అనే ధాతువునకు శత్రు ప్రత్యయం చేసినప్పుడు సన్ ప్రథమ విభక్తి, సతీ స్త్రీలింగం, దాని సప్తమి ఏకవచనంలో సతి పుంలింగే, సత్యాం స్త్రీలింగే। గచ్చంత్యాం పఠంత్యాం అని చదివాం కదా సప్తమి విభక్తి, అలాగే గచ్చతి పఠతి సతి సప్తమి విభక్తి ఏకవచనం పుంలింగే, తథా సతి। ఇదాनीं प्रकृते महत्यां बुभुक्षायां सत्यां यदा मम महती बुभुक्षा भवति अस्ति अहं किमपि कर्तुं न शक्नोमि इति भावः। यस्मिन् समये मम महती बुभुक्षा भवति तदा अहं किमपि कर्तुं न शक्नोमि इत्यर्थे कस्य अस्तित्वे कार्यं कर्तुं न शक्नोति, बुभुक्षायाः सत्त्वे। अतः बुभुक्षा शब्दस्य सप्तमी, तस्य क्रियापदस्य सत्याम् इति, महती इति तस्य विशेषणस्यापि सप्तमी। महत्यां बुभुक्षायां सत्यां, बुभुक्षायां सत्याम् अहं किमपि कर्तुं न शक्नोमि इति वदति। भवत्यः किमपि यच्छन्ति किम्? इदानीं मम बुभुक्षा अस्ति, बहुकालतः निरीक्षां कुर्वन् अस्मि, श्रान्तः अस्मि, किञ्चित् अन्नं यथा दुग्धम् अथवा नवनीतं यदस्ति तद् दातुं शक्नुवन्ति वा इति पृच्छति। गोपीभिः
किञ्चित् दुग्धं नवनीतं च दत्तं भक्षणे समाप्ते महर्षिः यमुनायाः पारगमनविषये किमपि कुर्यात् इति ताभिः चिन्तितं। ताः गोपिकाः चिन्तितवत्यः किं यदा महर्षेः भक्षणं भोजनं समाप्तं भवति तदा सः किमपि चिन्तयेत् किं नद्याः पारगमनविषये इति। अत्र पश्यन्तु भक्षणं यदा समाप्तं भवति पूर्तौतुन्दो क्रिया किं भक्षणं भोजनमु तिनडमु पूर्तेन तरुवात इत्यर्थे क्रिया समाप्तिः भक्षणमिति सामान्य भाववाचकशब्दः क्रिया नास्ति अत्र भोजनमु इत्यर्थः। महर्षे यमुनायाः पारगमनस्य का कथा क्षम्यतां परन्तु महर्षिणा किमपि न उक्तम् एव सः किमपि न वदति भो खादितवान् तूष्णीम् उपविष्टवान् विलम्बः जायते अन्धकारः आगतः इदानीं ताः गोपिकाः पृच्छन्ति हे महर्षे यमुनायाः पारगमनस्य का कथा भवान् उक्तवान् बुभुक्षायां सत्यां किमपि कर्तुं न शक्नोमि इदानीं बुभुक्षा शान्ता वयं दुग्धं दत्तवन्तः इदानीं किमपि करोतु किं चिन्तयन् अस्ति भवान् इति पृष्टवत्यः। गोपीषु पृच्छन्तीषु सतीषु यदा एवं गोपिकाः पृच्छन्त्यः सन्ति तदा व्यासः नदीमुपसृत्य प्रार्थनां कृतवान् किं हे यमुने यदि मया अद्य किमपि न खादितं तर्हि तेन महिम्ना तया शक्त्या भवती नदीजलस्य तथा विभागं करोतु येन वयं सर्वेपि सुखिनः अन्यत्तीरं गन्तुं शक्नुयाम। सः वदति किम् अहं प्रातः आरभ्य यदि किमपि न खादितवान् चेत् तर्हि उपवासव्रतं करोति उपवासबलेन उपवासशक्त्या भवती नद्याः मार्गं ददातु वयं तत्र गन्तुम् इच्छामः तथा मार्गं करोतु सुखेन वयं नदीतीरे पारं कर्तुं शक्नुयाम इति पृष्टवान्। एवं व्यासेन प्रार्थनायां कृतायां यमुना प्रसन्ना अभवत्। महर्षिः व्यासः दृष्ट्वा व्यासस्य वचनं श्रुत्वा झटिति नदी किम् अकरोत् मार्गम् अभवत् प्रसन्ना जाता सा द्विधा विभक्ता नदी भागद्वये विभक्ता मध्ये मार्गः आगतः। यमुनायां विभक्तायां यमुना यदा विभक्ता तत्र कश्चन मार्गः अपि दृष्टः सर्वेषां कृते मार्गः अपि प्राप्तः अस्ति। यथा कृष्णं वसुदेवः क्षम्यतां नन्दः गोकुलं नेतुं गतवान् तदापि यमुना नदी मार्गमददात् तथा अत्रापि मार्गः प्राप्तः। इदानीम् आश्चर्यम् अभवत् एतत् सर्वं दृष्टवतीनां गोपीनाम् आश्चर्यं सञ्जातं। ताः मनसि चिन्तितवत्यः भोः एषः वृद्धः 5 निमेषपूर्वमेव दुग्धं नवनीतं सर्वं खादितवान् मुनिना नवनीतं दुग्धं च याचित्वा खादितं पृष्ट्वा ददातु इति किन्तु अयं वदति मया किमपि न खादितं। भवतु एषः असत्यं वदेत् किमपि अस्माकं पुरतः नाटकं कर्तुं किमपि वक्तुं शक्नोति किन्तु यमुना नदी अपि किम् अकरोत् व्यासस्य उपरि विश्वासम् अकरोत् यमुनया अपि तस्मिन् विश्वसितं कथम् एतत् शक्यम् इति। एतस्य रहस्यं किमिति प्रश्ने कृते महोदय महर्षे एतस्य रहस्यं किमर्थम् एवं भवान् असत्यम् उक्तवान् किन्तु यमुना तस्य विश्वासं कृत्वा मार्गं ददाति एतत् कथं जातम् एवं प्रश्नं यदा अकरोत् प्रश्नः यदा कृतः तदा महर्षिः उक्तवान् इति ज्ञाप्यक्रिया कृतः प्रश्नः कृतः इति ज्ञापिकक्रिया इति। तदा वदति किं
భవతీభిः दुग्धं नवनीतं च अवश्यं दत्तं परन्तु मया तत् न खादितम् इति। इदानीं पुनः आश्चर्यम्, अरे दत्तमिति अङ्गीकरोति, भवान् खादितवान्, वयं सर्वाः दृष्टवत्यः, किन्तु पुनः वदति न खादितमिति। तदा पुनरपि सः उक्तवान्, तस्य अनुकरणम् अनुवृत्तिं करोति। नेक्स्ट् कण्टिन्यूशन्। मनुष्यः कर्म करोति एव, सर्वेपि कर्म कुर्वन्ति। अहम् अत्र उपविशामि, भवन्तः सर्वेपि मम पाठं शृण्वन्तः सन्ति, केचन न शृण्वन्ति, केचन लिखन्ति, केचन पाठं पश्यन्ति, केचन बान्धवाः यदि आगच्छन्ति तैः सह नमस्कारः इत्यादिकं वचनं कुर्वन्ति। भिन्नभिन्नकार्याणि वयं कुर्मः, परं किन्तु तत् कर्म ब्रह्मार्पणबुद्ध्या न करोति। एतत् कार्यं ब्रह्मार्पणं मम स्वलाभार्थं नास्ति, परब्रह्मनिमित्तम् अहम् एतत् करोमि। एतस्य यत्किमपि फलमस्ति परब्रह्मणः अनुग्रहः, तस्यैव निमित्तम्। अतः एव वयं पूजापाठे अन्ते यदा कदापि पूजां कुर्मः एतत् सर्वं ब्रह्मार्पणमस्तु इति समर्पयामः, ब्रह्मणे समर्पयामः। नाम कर्मण्येवाधिकारस्य मा फलेषु कदाचन इति बुद्ध्या यत्किमपि कुर्मः तत्र कर्मफलबुद्ध्या न कुर्मः। यत्किमपि कृतं ब्रह्मार्पणं कृतवान् इति बुद्ध्या न करोति। यदि सः ब्रह्मार्पणबुद्ध्या करोति तर्हि तस्य कर्मणः बन्धनं न भवति। नाम वयं यत्किमपि कुर्मः तत् भगवते पुनः समर्पयामः। तस्य पुण्यं पापं यत्किमपि भवतु, फलं भगवतः अस्ति, मम नास्ति इति फलं रहितजीवनं यदा वयं चिन्तयामः तदा फलेन सह कर्मणा सह बन्धनं न भवति। तस्य कर्म कृत्वापि सः कर्मफलरहितः भवति। तदेव कर्मण्येवाधिकारस्य मा फलेषु कदाचन इति श्लोकस्य अपि तात्पर्यं तदेव। तस्मात् लोकदृष्ट्या सः कर्म कुर्वन्नपि पारमार्थिकदृष्ट्या परमार्थदृष्ट्या कर्मकारी न भवति, कर्मस्य आचरणकर्ता न भवति। एतदेव मद्वचनस्य रहस्यम्। इत्युक्ते यत् दुग्धं पीतवान् अथवा यत् नवनीतं खादितवान् तत्सर्वं शरीरस्य अन्तः विद्यमानस्य ब्रह्मणे समर्पितवान्। भोजनं किमर्थं करोति इत्युक्ते शरीरे विद्यमानब्रह्मणः निमित्तम् अहम् एतत् समर्पितवान्, मम शरीरस्य निमित्तं नास्ति, मम फलनिमित्तं नास्ति इति बुद्ध्या सह खादितवान्। अतः यद्वचनमस्ति मया यत्किमपि न खादितम् इति वाक्यं सत्यं जातं। यमुनापि नद्याः मार्गम् अददात्। एतत् श्रुतवतीनां गोपीनां महान् विस्मयः जातः इति। एतावता कथा समाप्ता। अग्रे किञ्चित् सूचना अस्ति। वयं प्रतिदिनं भोजनं कुर्मः। भोजनसमये इदानीमपि गुरुकुलेषु मठमन्दिरेषु सर्वत्र वयमेकं श्लोकं पठामः। कः श्लोकः? ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणा हुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। बहुषु गृहेषु ब्रह्मार्पणम् इति श्लोकः भोजनात् पूर्वम् उच्यते। मनुष्येण सर्वं कार्यम् अहं यत् करोमि तद् ब्रह्म, यद्वारा करोमि तदपि ब्रह्म, यः करोति सोऽपि ब्रह्म इति सर्वं यद्वयं पश्यामः विश्वे तत्सर्वं ब्रह्मरूपेण यदि पश्यामः तर्हि दोषः नास्ति। तदेव वदति मनुष्येण सर्वं कार्यं ब्रह्मबुद्ध्या एव करणीयं, तदा एव तत् यज्ञस्वरूपं भवति। भोजनम् अपि यज्ञकार्यम्। अहं यत् खादामि तदपि यज्ञकर्म एव, तदपि ब्रह्मबुद्ध्या एव करणीयं। यथा कथायां महामुनिः व्यासः बोधितवान्। अर्पणक्रिया अपि ब्रह्म, ब्रह्माग्नौ ब्रह्मणा हुतं हविः अपि ब्रह्म। नाम यत् भोजनं खादति सः अपि ब्रह्म, अर्पणक्रिया अपि ब्रह्मकर्म। यद् वयं भोजनं खादामः तद् भोज्यपदार्थः अपि ब्रह्म। అదే యజ్ఞంలో వేసేటువంటి పదార్థాలు హవిఫ్ పదార్థం అంటారు, హవిస్సులు అంటాం, తదపి బ్రహ్మైవ.
ब्रह्मकर्मसमाधिना यः एतत् सर्वं करोति, आचरणं करोति, यज्ञयागादिकं करोति, तेन पुनः कुत्र गन्तव्यं? ब्रह्मैव गन्तव्यं, ब्रह्मस्थानमेव गन्तव्यम् इति कर्ता कर्म क्रिया यद्यद्वयं पश्यामः अथवा वयं यत् प्राप्तुम् इच्छामः फलं సర్వమపి బ్రహ్మ. అంటే యజ్ఞం చేసే వ్యక్తి చేసేటువంటి పని దేన్నైతే మనం ఇస్తున్నామో అది చేరుకోవలసిన పదార్థము మొత్తము ప్రపంచంలో ఉన్నదంతా కూడా బ్రహ్మ ఇది ద్రష్టవ్యం. తస్య తాత్పర్యార్థः अस्ति అత్ర యదస్తి ప్రదానం తత్ బ్రహ్మ. అత్ర వయం ప్రదానం కుర్మः, దానం కుర్మः, క్రియా బ్రహ్మ. యత్ ప్రదీయతే, దేన్నైతే ఇస్తాము కర్మ ఆధ్యాత్మికం తదపి బ్రహ్మ. యత్ర ప్రదీయతే, ఎక్కడిస్తాం మనము? అగ్నిలో ఇస్తాము, అగ్ని కూడా బ్రహ్మే, బ్రహ్మస్వరూపం. ఏన ప్రదీయతే ఇత్యుక్తే కర్త, యః దదాతి సహ, యజమానః అపి బ్రహ్మ. సర్వాపి క్రియ, ఈ యజ్ఞక్రియ ఏదైతే ఉందో క్రియా బ్రహ్మ ఇది యః విశ్వసితి తాదృశేన యజమానేన ప్రాప్తవ్యమపి బ్రహ్మైవ. సర్వం ఖల్విదం బ్రహ్మ ఇది తాత్పర్యం. ఏవం వయం యద్ భోజనం కుర్మః, భోజనమపి యజ్ఞక్రియాసదృశం మత్వా యద్వయం ఖాదామः తదపి బ్రహ్మ, యత్ కార్యం కుర్మः తదపి బ్రహ్మ. యస్మై శరీరే ఉదరే విద్యమానः అపి బ్రహ్మ. ఈ ఆహారం ఎవరికి ఇస్తున్నాము? శరీరంలో ఉన్నటువంటి బ్రహ్మకు. ఈ యజ్ఞక్రియ ద్వారా, భోజన పాచన క్రియ ద్వారా చేరుకోవలసినటువంటి మరణానంతరం చేరుకోవలసిన పదార్థం కూడా బ్రహ్మ పదార్థం. ఇది భావన యదా భవతి కోపి దోషः అహంకారబుద్ధిः అథవా మయా ఏతత్ కృతం, ఏతద్ మయా ప్రాప్తం, ఏతద్ మయా ప్రాప్తవ్యం ఇది మోహబుద్ధిः లోహబుద్ధిः చ न भवति इति भावः. अस्तु, अत्र को प्रश्नः अस्ति एतस् वाक्ये? अत्र ब्रह्मार्पणम् इत्यत्र प्रश्नः? अस्तु, इदानीम् अहं प्रश्नान् करोमि, वदन्तु. कः यमुनानद्याः अन्यत् तीरं गन्तुम् इष्टवान्? यमुनानद्याः तीरे सः कस्याः प्रतीक्षां कुर्वन् आसीत्? दुग्धं नवनीतं च गृहीत्वा तत्र काः आगताः? समीचीनं. सूर्य अस्तङ्गते अपि का न आगता? नौका. गोप्यः व्यासाय किं दत्तवत्यः? किं व्यासः गोपीभिः दत्तं खाद्यं खादितवान्? खादितवान्, किन्तु ब्रह्मार्पणं खादितवान् इति दोषः न अभवत्. खादने असत्यता नास्ति, किन्तु खादनदोषः तस्मिन् नास्ति. अस्तु, हे यमुने, ब्रह्मार्पण बुद्ध्या खादितवान् अनाना महोदय. सत्यं, ब्रह्मार्पण न आम्ना इति वदति चेत् पर्याप्तं. किं व्यासः गोपीभिः दत्तं खाद्यं खादितवान्? आं खादितवान्, पर्याप्तं. हे यमुने, यदि मया किमपि न खादितं तर्हि तेन महिम्ना भवती नदीजलस्य तथा विभागं करोतु येन वयं सुखेन अन्यतीरं गन्तुं शक्नुयाम इति यमुनानद्याः प्रार्थनां कः कृतवान्? व्यासः कृतवान्. समीचीनं. किं यमुनानदी व्यासे विश्वसितवती? आं विश्वसितवती. किं यमुनानदी विभक्ता? द्विविधा विभक्ता. व्यासः सर्वाणि कार्याणि कया बुद्ध्या करोति? ब्रह्मार्पण बुद्ध्या. एतस्मिन् पाठे सति सप्तमी अथवा सत्सप्तमी द्वयोः अपि समानं. సతి సప్తమి విడివిడిగా రాస్తే సప్తమి విభక్తి పదాలు, సత్సప్తమి అన్నా కూడా దోషం లేదు. సత్సప్తమి విభక్తి సహితాని రూపాన్ని 16 ముద్రితాని సంతి, తాని ఉద్ధృత్య పునః అత్ర లిఖन्तु. అభ్యాసः. ఇదాनीं సతి సప్తమి పాఠः చలति. పశ్యन्तु. అధ్యాపకే కక్ష్యాं ప్రవిష్టే ఛాత్రాः उत्थितवन्तः. వాక్యం కిం? అధ్యాపకే
कक्ष्यां प्रविष्टे छात्राः उत्थितवन्तः। किं कार्यं जातम्? उत्थितवन्तः इति कार्यं जातम्। एतत् జ్ఞాప్యక్రియ మనకి తెలియజేస్తున్న వాక్యంలో తెలియజేస్తున్న క్రియ ఏమిటి? లేచి నిలబడ్డారు అందరూ. తత్ కార్యం కయా బోధ్యతే ఇత్యుక్తే అధ్యాపకస్య ప్రవేశः। तदेव अग्रे पश्यन्ति। यदा अध्यापकः कक्षां प्रविष्टवान् तस्मिन् समये सर्वे उत्थितवन्तः। कदा उत्थितवन्तः इति प्रश्नस्य वाक्यं यस्मिन् समये अध्यापकः प्रविष्टवान्, सा ज्ञापिकक्रिया। ज्ञापिकाक्रिया अस्ति। यदा अध्यापकः प्रविष्टवान् तस्मिन् समये सर्वे उत्थितवन्तः। జ్ఞాప్యక్రియ ముఖ్య క్రియను జ్ఞాప్యక్రియ తెలియచేసేటువంటి క్రియ. ఏదైతే ఆ క్రియను తెలియచేస్తుందో, సందర్భాన్ని తెలియచేస్తుందో, సన్నివేశాన్ని తెలియచేస్తుందో అది జ్ఞాపక క్రియ అథవా జ్ఞాపికా క్రియ అనొచ్చు. యదా అధ్యాపకः కక్షాం ప్రవిష్టవాన్ తదా ఛాత్రాः उत्थितवन्तः इत्यर्थः वाक्यस्य। अत्र द्वे क्रिये स्तः। किम्? अध्यापकस्य प्रवेशः, छात्राणाम् उत्थानम्। अंशद्वयम्। अध्यापकस्य प्रवेशः, छात्राणाम् उत्थानञ्च। इदानीं छात्राणाम् उत्थानं कदा भवति इति जिज्ञासायाम् अध्यापकस्य प्रवेशः यदा भवति तदा इति ज्ञायते। अध्यापकस्य प्रवेशक्रिया छात्राणाम् उत्थानक्रियायाः कालं ज्ञापयति। सर्वेषाम् उत्थानं कदा भवति इत्युक्ते अध्यापकस्य आगमने। अत्र उत्थानं प्रवेशं न ज्ञापयति, किन्तु प्रवेशः उत्थानक्रियां बोधयति। सर्वे छात्राः कदा उत्तिष्ठन्ति इत्युक्ते यथा अन्धकारः गतः कदा? सूर्ये उदिते अथवा दीपे प्रज्वालिते। దీపం వెలిగించినప్పుడు అంధకారం నశిస్తుంది. ఇప్పుడు అంధకారం నశించడం అనేటువంటి దాన్ని తెలియజేసేది ఏమిటంటే ప్రకాశం ఉండడం. అది జ్ఞాపక క్రియ, జ్ఞాప్య క్రియ ఇది క్రియాద్వయం భవతి. అధ్యాపకస్య ప్రవేశక్రియా ఛాత్రాణాం उत्थानक्रियायाः కాలం జ్ఞాపయతి इत्यर्थः। ततश्च कालविषये अध्यापकस्य प्रवेशः ज्ञापकक्रिया, छात्राणाम् उत्थानं ज्ञाप्यक्रिया। एतादृशे प्रसङ्गे ज्ञापकक्रियायाः आश्रयस्य सप्तमी विभक्तिः भवति। ज्ञापकक्रिया कस्मिन् अस्ति? अध्यापके अस्ति। प्रवेशः इति क्रिया कस्मिन् अस्ति? अध्यापके। अध्यापके सप्तमी विभक्तिः भवति। सा क्रिया अध्यापके अस्ति इति कृत्वा सा क्रिया अध्यापकस्य विशेषणत्वेन तत्रापि सप्तमी विभक्तिः भवति। तदेव वदति। एतादृशे प्रसङ्गे ज्ञापकक्रियायाः आश्रयस्य सप्तमी विभक्तिः भवति। एषा सति सप्तमी इति उच्यते। भावसप्तमी इत्यपि तस्य नाम। अस्य व्यवहारः अस्ति। पूर्वस्मिन् उदाहरणे कालज्ञापकक्रियायाः आश्रयः अध्यापकः, अतः अध्यापकशब्दात् सप्तमी। प्रविष्टः इति क्रिया अध्यापकस्य विशेषणं। गतवान्, गतः, प्रविष्टवान्, प्रविष्टः इत्यादीनि पदानि अध्यापकस्य विशेषणानि सन्ति। अतः विशेषणविशेषभावानुसारं तत्रापि सप्तमी भवति। अध्यापके प्रविष्टे। प्रविष्टे इति तु अध्यापके इत्यस्य विशेषणम् इति ततोपि सप्तमी विभक्तिः। सप्तमी विभक्त्यन्तशब्दस्य प्रयोगे यदि शब्दः पुंलिङ्गे नपुंसकलिङ्गे वा तर्हि सति इति रूपं भवति। रूपं किं? सति। प्रविष्टे सति, गते सति, हन्यमाने सति इति सति इति भवति।
यथा अध्यापके प्रविष्टे मित्रे आगते यदि स्त्रीलिङ्गं चेत् तस्य सत्याम् इति विशेषं सती इति स्त्रीलिङ्गशब्दः सति అనేటువంటిది సన్ అనేటువంటి శబ్దానికి సప్తమి ఏకవచనం तस्यैव सप्तमी विभक्त प्रथमा विभक्तौ सती नदी इव रूपं भवति तस्य सप्तमी विभक्तिरूपं सत्यां गीतायां प्रविष्टायां यदा गीता कक्षायां प्रविशति तदा इत्यर्थे गीता बालिका अस्ति अतः स्त्रीलिङ्गे सप्तमी गीतायां प्रविष्टायां सत्याम् इति भवति अत एव इयं सती सप्तमी इति वा उच्यते अत्र एकं स्मर्तव्यं वाक्ये सति सति इति पदम् अनिवार्यं नास्ति तद् न भवति चेदपि भावः एव अध्यापके प्रविष्टे छात्राः उत्तिष्ठन्ति इत्यपि वाक्यं शुद्धम् अध्यापके प्रविष्टे सति छात्राः उत्तिष्ठन्ति इत्यपि शुद्धं సతి అనేటువంటి పదము అనివార్యం కాదు అది లేకపోయినా కూడా భావం వస్తుంది అందుకనే భగవద్గీత శ్లోకాల్లో ముందర చెప్పిన 4-5 శ్లోకాల్లో ఎక్కడ కూడా సతీ సత్యం అనేటువంటి పదాలు లేవు రజసి ప్రవృద్ధే ఏతాని భవంతి ఇది వాక్యే తత్ర సతి ఇది పదం నాస్తి అనివార్యం నాస్తి కానీ అక్కడ భావాన్ని తెలియజేస్తుంది అస్తు ఇదాनीम् ఉదాహరణాన్ని పశ్యంతు సన్నిహితే కాలే సర్వం ఫలతి కాలే సన్నిహితే సతి సర్వం ఫలతి యానే ఆగతే సతి సర్వే అతుష్యన్ సర్వే సంతుష్టాః భవన్ కస్మిన్ సమయే యానం యదా ఆగచ్చతి तदा याने आगते सति सर्वे अतुष्यन् काले सन्निहिते सति सर्वं फलति समस्यायाम् उपस्थितायां समस्या उपस्थिता अस्ति तदा सर्वेपि धैर्यं त्यक्तवन्तः अथवा धैर्यं न त्यक्तव्यम् इति वदति तदा समस्या इति शब्दस्य सप्तमी समस्यायां तस्य विशेषणम् उपस्थिता इति शब्दस्यापि सप्तमी उपस्थितायां सत्यामिति स्त्रीलिङ्गस्य पदम् अतः स्त्रीलिङ्गे अस्माभिः धैर्यं न त्यक्तव्यं धैर्याన్ని విడిచిపెట్టకూడదు ఎప్పుడు కష్టములు ఎదురైనప్పుడు సమస్యలు వచ్చినప్పుడు ఏవం సमीचीनं समस्यायाम् उपस्थितायां सत्याम् अस्माभिः धैर्यं न त्यक्तव्यम् एवमेव द्विवचने बहुवचनेपि सप्तमी विभक्तिः भवति अत्र एकवचनस्य उदाहरणं दृष्टवन्तः द्विवचने बहुवचनेपि भवति रामलक्ष्मणयोः आगतयोः वने सर्वेपि सन्तुष्टाः अभवन् इत्यपि वाक्यं भवति सीतारामलक्ष्मणाः वने गतेषु क्षम्यतां सप्तमी खलु बहुवचनं सीतारामलक्ष्मणेषु वने गतेषु अथवा वनं गतेषु दशरथः मृतः दशरथः कदा मृतः सीतारामलक्ष्मणाः यदा वनं गतवन्तः इति वाक्ये अपि सप्तमी भवति बहुवचने सीतारामलक्ष्मणेषु वनं गतेषु दशरथः दिवङ्गतः इति द्विवचने बहुवचनेपि वाक्यानि भवन्ति क्रमशः वयं पठामः द्विवचने बहुवचने चापि तस्य प्रयोगः भवति वाक्येषु सति सप्तमी विभक्तेः प्रयोगार्थं तप् प्रत्ययान्तस्य सप्तमी विभक्तिरूपाणि स्मरता गतः गते गतयोः गतेषु पुंलिङ्गे नपुंसकलिङ्गे च समानं गते गतयोः गतेषु दृष्टे दृष्टयोः दृष्टेषु श्रुते श्रुतयोः श्रुतेषु सन्निहिते सन्निहितयोः सन्निहितेषु स्त्रीलिङ्गे गता गतायां गतयोः गतासु दुष्टायां दृष्टायां दृष्टयोः दृष्टासु एवं रूपाणि स्मरन्तु अग्रे वाक्यप्रयोगम् अस्माभिः पठ्यते जानीत ज्ञापकक्रियायाः आश्रयः कर्ता कर्म च भवति
एतत् किञ्चित् अभ्यासं भवन्तः कृत्वा आगच्छन्तु मङ्गलवासरे शनिवासरे अनन्तरं वयम् एतस्य पठित्वा अग्रे गच्छामः 1.9.3 9.4 पर्यन्तं भवन्तः अभ्यासं कृत्वा आगच्छन्तु अग्रिमकक्षा पुनः शनिवासरे अस्माकं भविष्यति शनिवासरे कस्यापि कष्टमस्ति आं महोदय कष्टमस्ति शनिवासरे न महोदय यदि कस्यापि कष्टमस्ति वैयक्तिकरूपेण मया सह वार्तां कुर्वन्तु प्रबोधनवर्गे अत्र समूहे कदाचित् सङ्कोचः मास्तु वैयक्तिकरूपेण वार्तां करोतु इदानीम् अग्रिमे शनिवासरे अस्माकं कक्षा भविष्यति शनिवासरे प्रबोधनवर्गं प्रबोधनवर्गं गच्छति वा आं महोदय के गच्छन्ति प्रबोधनवर्गं अस्तु मया सह वैयक्तिकरूपेण वैसे स्थापयन्तु वयम् अनन्तरं चर्चां कुर्मः इदानीं सद्यः तु शनिवासरे कक्षा अस्ति अकस्मात् यदि न भवति तत् चिन्तयामः इदानीं तु अस्ति शान्तिमन्त्रेण कक्षां समापयामः अत्र आं महोदय सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः नमो नमः पुनः धन्यवादः महोदय।